नमस्ते भगवत गीते अध्यायम ऐंद कर्म सन्यास योगम श्लोकम ऐंद यत् सांख्यै प्राप्यते स्थानम् तद्योगैर् अपि गम्यते एकं सांख्यं च योगं च यः पश्यति स पश्यति। श्लोकम् आर सन्यासस्तु महाबाहो दुःखं माप्तुं मयोगतः योगो युक्तो मुनिर्ब्रह्म न चिरेनाधिगच्छति। श्लोकम् 7 योगयुक्तो विशुदात्मा विजिदात्मा जितेन्द्रियाः सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते। श्लोकम् 8 नैव किञ्चित् करोमीति युक्तो मन्यते तत्त्ववेत् पश्यान् श्रीमान् स्पिरग्नाशिन् अशनागच्छन् स्वं शिशन्। नंदी।